पिपासितः काकः। एकं वने एकं काकः अस्ति। एकं दिने काकः बहु पिपासितः। काकः अत्र पश्यति जलं नास्ति, तत्र पश्यति जलं नास्ति। काकः सर्वत्र पश्यति जलं नास्ति। काकः दूरं दूरं गच्छति। एकं घटं स्वल्पं जले अस्ति। काकः चिन्तयति। काकः शिलाखण्डं स्वीकरोति, जले स्थापयति। अनन्तरं शिलाखण्डं स्वीकरोति, जले स्थापयति। जले उपरि आगच्छति। काकः सन्तोषं, बहु सन्तोषं पिबति। काकः अनन्तरम् उडयति।